वरुणच महिष सर्वयकं तस्मै विधवे पुरोहतं पुरुक्षो सनप्रजाये हर्यस्वामयेन्द्रमानोरेशो मापादाः येन सपत्नामवते भवत्विन्द्राग्निभ्यामवपादामुदेत वसवो रुद्रा आदित्या उपरिस्पृशो मोघ्रं चेत्तारामधिराजमग्रम् अर्वाचमिन्द्राममुतो हवामहे योगो चित्रमचितस्वचित्यः इमं नो यज्ञं विहवे विश्वस्वास्या कुर्मो हरिवो मेदिनं त्वा ॐ ध्रुवं ते राजा वरुणो ध्रुवं देवो बृहस्पतिः ध्रुवं ते इन्द्रश्चाग्निश्च राष्ट्रं धारयतां ध्रुवं ध्रुवम् अयं मुहूर्तो सुमुहूर्तः अस्तु मुहूर्तकाले सूर्याग्रहाणां नवानां मच्छन्तानुबन्धफलसिद्धिरस्तु ॐ देवीं वाचमजनयन्त देवस्तां विस्वरूपाः असमो वदन्ते सानमन्त्रेषु मूर्धं गवाना भेरुद्वाक्ष्मामुष्टदयित अयं मुहूर्तः अस्तु यशिवो नाम रूपाभ्यां या देवी सर्वमङ्गलम् तयो संस्मरणार्थं सां सर्वदा जयमङ्गलम् शुक्लां भद्रं विष्णुं शशिवर्णं चतुर्भुजं प्रसन्नवदनं ध्यायेत् सर्वविघ्नोपशान्तये तदेव लग्नं सुदिनं तदेव ताराबलं चन्द्रबलं तदेव नित्यं सर्वसम्पदं लोकाभिरामं श्रीरामं भूयो भूयो नमाम्यहं सर्वमङ्गलमाङ्गल्ये शिवे सर्वार्थसाधिके शरण्ये त्र्यम्बके देवी नारायणे नमोस्तुते श्रीलक्ष्मीनारायणाभ्यां नमः उमामहेश्वराभ्यां नमः वाणी हिरण्यगर्भाभ्यां नमः सचे पुरन्दराभ्यां नमः अरुन्धती वसिष्ठाभ्यां नमः श्री सीतारामभ्यां नमः रामनेभ्यो महाजनेभ्यो नमो नमः अवैत्रा पवित्रो वा सर्वावस्थायुतो विवा यस्मने पुनरीकाक्ष सभायाद्यतस्ति पुनरीकाक्षाय नमः हस्तं प्रक्षाल्य आचम्य ओम केशवाय स्वाहा नारायणाय स्वाहा माधवाय स्वाहा गोविंदाय नमः गोविंदाय नमः विष्णुवे नमः वसुदेवाय नमः त्रिविक्रमाय नमः वामनाय नमः श्रीधराय नमः ऋषिकेशाय नमः पद्मनाभाय नमः धामोदराय नमः संकर्षणाय नमः वासुदेवाय नमः प्रद्युम्नाय नमः सुषुम्नाय नमः ज्योतिषाय नमः नारसिंहाय नमः अच्युताय नमः जनार्दनाय नमः उपेन्द्राय नमः हरये नमः श्रीकृष्ण परब्रह्मणे नमः गोविंद गोविंद गोविंदाय नमः उत्तिष्ठन्तो भूतपिशाचाः एते भूतकारकाः एतेषां विरोधेन ब्रह्मकर्म समारभे ओम भूर्भुवः ओम स्वः ओम महः ओम जनः ओम तपः ओम सत्यं ओम तस्मिन् यज्ञं भर्गो देवस्य धीमहि धियो यो न प्रचोदयात् ओम आपो ज्योतिरसनामृतं ब्रह्मभूतभवस्वरं मम उपाता प्रदक्षिणद्वारा श्री परमेश्वरमुद्दिश्य परमेश्वरप्रीत्यर्थं महाशिवरात्माय प्रवर्तमानस्य अच्युतमनः द्वितीयपदार्थे श्वेतवराह कल्पे वैवस्वतमन्वन्तरे कलियुगे प्रथमपादे जम्बूद्वीपे भारतवर्षे भरतखण्डे वीरोः दक्षिणदिग्भागे श्रीशैलसप्राग्भागे कृष्णाकार्ययो मध्यप्रदेशे आदि कार्यालय सन्निधौ अस्मिन् वर्तमान व्यावहारिक चान्द्रमानेन श्री क्रोधनाम संवत्सरे उत्तरायणे वसन्तऋतौ शुक्लपक्षे नवम्यादितो वासरः वासरयुक्तानां सौम्यवासरयुक्तानां शुभनक्षत्र शुभयोग शुभकर्ण एवं विशेष विशिष्टायां श्रीमान् श्रीमतः काशी गोत्रोद्भवस्य तुलसी गोत्रोद्भवस्य चन्द्रशेखरनामधेयस्य भाग्यश्रीनामधेयस्य भाग्यश्रीनामधेयस्य अक्षय नामधेयस्य आकांक्ष नामधेयस्य अभिषेक नामधेयस्य यरगొండబాల నియోజకవర్గ యువజన శ్రామిక పార్టీ అత్యంత ఆనుకూల ప్రసిద్ధంగా యరగొండబాల గ్రామ ప్రజల అఖండ మెజారిటీ తీర్చడం యరగొండబాల గ్రామ ప్రజల నియోజకవర్గ శాసనసభ అధికారి యోగత శుభఫలం తీర్చడం శ్రీరామచంద్రమూర్తి పట్టాభిషేకం నిర్వహించాలైన షోడశ ఔపచారిక పూజనం కరిష్యే ఆలో నిర్విఘ్నేన పరిసమాప్యార్థం శ్రీ మహాగణాధిపతి పూజనం కరిష్యే श्री कंस समुद्रे विष्णुः कंठे दशमासदाः मूले ततस्ततो ब्रह्मा मध्ये मातरो गुणासदाः कुक्षौ तो सागरा सर्वा सप्तदेवा वसुंधरा ऋग्वेदो यजुर्वेदो सामवेदो अथर्वणाच्छितो अंगै च सहिता सर्वे तासां समासिताः ओम आत्मशेने सुदावते पवित्रे परिरक्षणे भुक्तैव यज्ञेषु वर्तते आपो वायुः सर्वं विश्वं भूतान्यापो वसवातो नमापो अमृतापो सम्राणापो वीराणापो स्वराणापो ज्योतिपुष्यापो यजुर्पुष्यापो सत्यमापो ओम भूर्भुवस्वापो ओम गंगे चंद्रे च कृष्णे गोदावरी सरस्वती नर्मदे सिंधु कावेरी जले संसर्गितं कुरु आत्मानश्च सम्प्रोक्ष देवात्मानश्च सम्प्रोक्ष गणपतिं भवामहे कविं कवीनां बहुमस्य वस्तवं ज्येष्ठराजं ब्रह्मणस्पदा आनन्दवर्धते सीतसादनं ओम भूर्भुवस्वाहायामि ओम भुवः ओम स्वहायामि ओम भूर्भुवस्वाहायामि स्थापयामि पूजयामि ओम स्थिरो भव वरदो भव सुप्रसन्नो भव सदा संकुरो भवतु
सूर्यकोटि समप्रभा निर्विघ्नं कुरु मे देव सर्वकार्येषु सर्वदा ओम आपोष्टामय नमः स्थानमुदे तदात्मा नमः सर्वपुरुषाय नमः श्री महागणाधिपतये नमः नानाविध परमपुष्प अक्षतान् समर्पयामि धूपं वनस्पतिभैदिके नानागन्धैः सुसमिता आग्रे सर्वदेव धूपं श्री महागणाधिपतये नमः ओम आग्रापयामि साधने कार्ते समितवैनयोस्तये गृहानुमतदीपं त्रैलोक्यनाथः अद्वैतदेव नमस्कारामि भवदेवार्कनैवेद्यं ओम भूर्भुवस्वः तत्सवितुर्वरेण्यं भर्गो देवस्य धियो यो नः प्रचोदयात् सत्सर्वज्ञान प्रशंसामि अमृतमस्तु अमृतमस्तयसि अस्मिन् ग्रामे यरकपालनियोजकवर्गयुवतस्नामिकैकपाठाधिकारियोगप्रसिद्धं आचार्यकालश्री महालक्ष्मी गणपतिमित्रं आर्यवर्णिमे समर्पयामि वदपक्षवर्णिमे समर्पयामि ओम प्राणाय स्वाहा प्राणाय स्वाहा ज्ञानाय स्वाहा उदानाय स्वाहा समानाय स्वाहा मध्य मध्य उत्सवाय समर्पयामि भोगे परिसकर्पूरे नागवल्ली धरेर्दं रुद्राचूर्णं समायितं ताम्बूलं प्रतिप्रहृतामि तदै नमस्कारः ताम्रचरणं शुद्ध आचमे अगौरेभ्यो तगौरेभ्यो भगवतरेभ्यः सर्वेभ्यो सर्वसर्वेभ्यो नमस्ते स्तुतिरूपेभ्यः साम्राजं च विराजं च मे श्रीराचने गृहे लक्ष्मी राजसमुखे श्री मासनं सुजामसि आनन्दकर्पूरदीपनीराजनं पार्वती सुते हर महादेव शंभो शंकर जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की जय बोलो गणेश महाराज की मंदिरलाल चंद्रशेखर कमाई करतो मंदिरलाल ओम धातामस्ताचमुदाजहान चक्रं प्रविद्वान् प्रतिसत्सतत्रः त्वमेवं विद्वान् प्रहतपते नान्यपन्थायनाय विद्यते सहस्रशीर्षं देवं विश्वाक्षं विश्वसम्भवं जानिकानिभावाने जन्मानुविदायत नारिदायतनसन्ति वरस्कमदेवते पापोऽहं पापकर्माहं पापात्मं पापसम्भवः कायमान् कृपया देवासनां नमः अन्यथा सर्वं नास्ति तदेव सर्वं भव तस्मात् कारुण्यपालेन आप हमें समझदार को बहुत पूजा समर्पयामि ना ये सो కొంచెం వెనక్కి రావాలన్నా వెనక్కి రావాల పక్కకి వెళ్ళాలి ఓం ధ్యాతవేదసే సమర్పయామో మరాతీయతో విరహాతి వేదః సనం పరిషదతి దుర్గాని విశ్వానాదే వసిద్ధం దరితాచే తామత్మేవనాం తపసా ఫలంతే వైరోచనే కర్మఫలేషు దుష్టా దుర్గాం దేవీం సర్వహం ప్రపంచే సుదర్శనసే నమః ఆత్మే త్వం పారయానవ్యో అస్మాన్ సర్వగ్రహణం దుర్గాని విశ్వా భూచములే బహుదానములే భవతోకాయ కన్యాయ సంవ్యో విశ్వానినో దుర్గః జాతవేద సిద్ధన్నావ అతి దురితాతి పరిషి ఆత్మే నత్రివన్ మనసా భ్రమణో అస్మాకం భోచరితా తరుణా మనో దుర్భి ప్రచోదయాత్ ఓం శాంతి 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 तस्मै ब्रह्मा च आयुकीर्तिं प्रचोदयात् भागधेयेनैवैनं प्रणयते ब्राह्मणानशे उद्धरेतो ब्राह्मणो वै सर्वा देवता सर्वाभिरे देवता विरुद्धनति यावती वै देवतास्ता सर्वा वेदमिति ब्राह्मणे वसन्ते तस्मात् ब्राह्मणेभ्यो वेदविभ्यो दिवे दिवे नमस्कुर्यामाशीलं दीपे भेदा एव देवता प्रीणातु भया आप्यानन्तरायाय सर्वस्तोमोऽधिरात्रोत्तमो महद्भवति सर्वस्याप्यै सर्वसजित्यै सर्वमेव तेन आप्नोति सर्वं जयति शतं देव शरदो वर्धमान इच्छति निगमो भवति शतमित शतं दीर्घमायुः वरुतयेन वर्धयन्ति शतमेन मेवा शतात्मानं भवति आयुष्याभिर्वर्धत तेनै प्रतीचेदिशे पश्चिमदिग्भागे वर्णो देवता भूमकोटाभिर्वर्धत तेनै उदीचेदिशे उत्तरदिग्भागे कुबेरो देवता ऐश्वर्याभिर्वर्धत तेनै भूर्भुदिग्भागे ब्रह्मसमान ब्राह्मण आशीर्वादपर्यन्तं धनं धान्यं पशुपुत्रलाभो दीर्घमायुः अस्मिन् ग्रामे यस्मिन्नपालग्रामनियोजकवर्ग योजनसामभाज अधिकारमेधानिधि शासनस्य अधिकारफलसिद्धिरस्तु तद्भवन्तो भवन्तु तदास्तु सर्वे जना सुखिनो भवन्तु तदास्तु रोचनो रोचमानस्य शोभनो शोभमानस्य कल्याणः जय श्री रमण गोविन्द